श्रीगुरुभ्यो नमः। वागीशाद्या सुमनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्या स्युः तं नमामि गजाननम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। चतुर्थाध्यायस्य चतुर्थे पादे चतुर्थम् अधिकरणं तत्प्रख्याधिकरणम्। पूर्वस्मिन् अधिकरणे अर्थात चित्राधिकरणे वाक्यभेद भयात् चित्रादि शब्दानां कर्मनामधेयत्वं निरूपितम्। प्रपूर्वाधिकरणे अर्थात उद्भिदधिकरणे मत्वर्थलक्षणा भयात् उद्भिदादि शब्दानां कर्मनामधेयत्वं निरूपितम्। अधुना यौगिका शब्दाः अपि न वर्तन्ते, अथ च तत्र मत्वर्थलक्षण भीतिरपि नास्ति, दोषोऽपि नास्ति। एवं चित्रयायजेत इत्यत्र इव वाक्यभेददोषोऽपि नास्ति। तादृशशब्दानां विषये विचारः क्रियते। उदाहरणत्वेन किं वाक्यं गृहीतम् इत्युक्ते अग्निहोत्रं जुहोति, आघारमाघारयति इत्यादीनि वाक्यानि गृहीतानि। तत्र अग्निहोत्रादि शब्दानां कर्मनामधेयत्वम् उत गुणसमर्पकत्वम् इति विचारः प्रवर्तते। गुणसमर्पकत्वं गुणविधाजकत्वमेव तेषां शब्दानाम् इति पूर्वपक्षी कथयति। किं कारणं? पूर्वपक्षी कां युक्तिं प्रदर्शयति इत्युक्ते चित्रादिशब्देषु भवता वाक्यभेदभयात् कर्मनामधेयत्वम् अङ्गीकृतम्, उद्भिदादिशब्देषु तु मत्वर्थलक्षणभयात् कर्मनामधेयत्वम् अङ्गीकृतम्। एतेषु अग्निहोत्रादिशब्देषु तु तादृशदोषः कोऽपि नास्ति पूर्वोक्तः। तस्मात् अग्निहोत्रादिशब्दानां गुणविधाजकत्वमेव इति कथयति। अतः पूर्वाधिकरणेन सह अस्य अधिकरणस्य प्रत्युदाहरणसङ्गतिः अस्ति इति ज्ञातव्यम्। अधुना अत्र श्लोकः पठ्यते। चतुर्थाधिकरणम् आरचयति अग्निहोत्रं जुहोत्याघारमाघारयतीत्यमु विधेयो गुणसंस्कारो आहोस्वित् कर्मणामणि अग्नये होत्रमत्रेति बहुव्रीहि गतो नलः गुणो विधेयो नामत्वे रूपं न स्यात् क्षरद्घृते संस्क्रियाघारमाघारयतीत्युक्ता द्वितीयया आघारेत्यग्निहोत्रेति यौगिके कर्मणामणि अग्निर्ज्योतिरिति प्रोक्तो मन्त्राद्देवस्तथा घृतं चतुर्गृहीतवाक्योक्तं द्वितीयायास्त्वियं गतिः नासाधिते हि धात्वर्थे करणत्वं ततोऽस्य सा साध्यतां वक्ति संस्कारो नैवाशङ्क्यः क्रियात्वतः। अस्मिन् अधिकरणे पञ्चश्लोकाः वर्तन्ते। प्रप्रथमम् अस्माभिः एकस्मिन् अधिकरणे पञ्चश्लोकाः दृश्यन्ते। एतेषाम् अर्थविवरणं क्रियते। अग्निहोत्रं जुहोति, आघारम् आघारयति इत्यत्र अग्निहोत्रशब्दस्य कर्म नामत्वे द्रव्यदेवतयोः अभावात् यागस्य स्वरूपमेव न सिद्ध्येत्। पूर्वपक्षी सिद्धान्तिनः उपरि दोषमारोपयति। अर्थात् भवता सिद्धान्तिना अग्निहोत्रादि शब्दैः कर्म नाम उच्यते इति सिद्धान्तिना भवता अङ्गीक्रियते। तथा सति किं भवति इत्युक्ते अस्मिन् कर्मणि रूपसिद्धिर्न भवति, द्रव्यं देवता च यागस्वरूपे भवतः।
तन्न स्यात् इति कथयति। कथं पश्यन्तु, पूर्वपक्षिणा अग्निहोत्रम् इत्यत्र अग्निदेवता विधीयते अंगत्वेन इति कथयति पूर्वपक्षी। यदि अत्र अग्निहोत्र शब्दः कर्मनामधेयं तर्हि देवता लाभः न स्यात्। एवमेव अग्नि आघारम् आघारयति इत्यत्र आघार शब्देन आज्यं विधीयते। यदि आघार शब्दः कर्मणः नामधेयं तर्हि तत्र द्रव्यलाभः न स्यात्। तत्सर्वं मनसि निधाय वदति, अग्निहोत्र शब्दस्य कर्मनामत्वे द्रव्यदेवतयोः अभावात् यागस्य स्वरूपमेव न सिद्ध्येत्। तस्मात् अग्निदेवतारूपः गुणः अनेन दर्विहोमे विधीयते। दर्विहोमाः इति केचन वर्तन्ते, केषाञ्चित् कर्मणां संज्ञा दर्विहोमः इति संज्ञा। तत्र तादृश पात्रवत् कर्म अनेन नाम्ना निर्दिश्यते। तत्र अग्निहोत्रमपि तादृशं कर्म वर्तते, तदपि कर्म दर्विहोमः भवति। आघार शब्दश्च, अधुना अग्निहोत्र विषये शब्द विषये पूर्वपक्षी स्वकीयं मतम् अवदत्। आघार विषये उच्यते, आघार शब्दश्च घृ क्षरण दीप्त्योः इत्यस्मात् धातोः उत्पन्नः अयं शब्दः कं पदार्थं बोधयति इत्युक्ते क्षरद्घृतम् आचष्टे। क्षरद्घृतम् इत्युक्ते एवं सेचनं क्रियते किल, अनुस्यूततया क्षरणं, क्षारणम् इत्यपि उच्यते। सोट्रद् அப்படின்னு சொல்றோம் இல்லையா, तदेव क्षरण शब्देन उच्यते। क्षरद्घृतं केवल घृतं नास्ति, क्षरद्घृतम् आचष्टे। आघार शब्दः एतादृश अर्थं बोधयति इत्यर्थः। तस्मिंश्च घृते द्वितीया विभक्त्या संस्कार्यत्वं प्रतीयते। किञ्च अत्र पश्यन्तु, आघारम् आघारयति, अग्निहोत्रं जुहोति इति भवति। इदं किमर्थं स्वीकृत्य वदति पूर्वपक्षी विशिष्य इत्युक्ते, यदि कर्मनामधेयं भवेत् अग्निहोत्र शब्दः वा आघार शब्दः वा, तर्हि अग्निहोत्रेण एवं आघारेण इति तृतीयान्तः शब्दः भवेत्। उद्भिदा यजेत इत्यत्र अस्माभिः तथैव किल दृष्टः अयं शब्दः, एवं चित्रया यजेत इत्यत्रापि कर्मनामधेयत्वे तेषां तृतीयान्तत्वं स्यात्, परन्तु तथा नास्ति। अत्र द्वितीयान्तत्वमेव वर्तते तेषाम्। अतः अनेन द्वितीया विभक्त्या, अनया द्वितीया विभक्त्या किम् अवगम्यते इत्युक्ते, तेषां संस्कारः संस्कार्यत्वम् अवगम्यते। पश्यन्तु, व्रीहीन् प्रोक्षति इति वर्तते। व्रीहीन् प्रोक्षति इत्यत्र व्रीहि शब्दोत्तरं द्वितीया वर्तते। सा द्वितीया व्रीहेः उद्देश्यत्वं गमयति। उद्देश्यत्वं च चतुर्विधं भवति। उत्पत्ति आप्ति विकृति संस्कार उत्पत्ति रूपा किं तत्र उत्पत्तिः अपि उत्पत्ति रूप उद्देश्यं भवति। क्वचित् उत्पद्यते इत्यर्थः। एवं आप्तिः प्राप्तिः, विकृतिः व्रीहीन् अवहन्ति इत्यादिषु, एवं संस्कारः। अत्र चतुर्थः यः प्रकारः उक्तः स एव वर्तते। तस्मात् व्रीहीन् प्रोक्षति इत्यत्र व्रीहेः उद्देश्यत्वं सिद्ध्यति इति अस्माभिः पठितं वर्तते पूर्वं। तद्वदेव अत्रापि आघारम् इति द्वितीयया विभक्त्या आज्यस्य संस्कार्यत्वम् अवगम्यते। तदेव पूर्वपक्षिणा उच्यते, तस्मिंश्च घृते द्वितीया विभक्त्या संस्कार्यत्वं प्रतीयते। तच्च संस्कृतं घृतं कुत्र विनियुज्यते इत्युक्ते, उपांशु याजे द्रव्यं भवति। संस्कृतस्य पदार्थस्य क्वचित् विनियोगः वक्तव्यः। प्रकृतस्थले आज्यं द्रव्यं संस्कृतम्। अधुना तस्य कुत्र विनियोगः इत्युक्ते,
उपांशुयागे विनियोगः तच्च संस्कृतं घृतम् उपांशुयाजे द्रव्यं भवति तस्मात् अग्निहोत्र आघार शब्दौ गुण संस्कारयोः विधायकौ इति प्राप्ते। पूर्वपक्षः गृहीतः वा? गृहीतः न ஆகார ஆகார கர்மாவையும் அதாவது ஆகாரம் ஆகாரயதி அப்படிங்கிறதையும் அக்னிஹோத்திரம் ஜுஹோதியும் சேர்த்து வச்சுன்னு பேசுறாரா நான் उदाहरणद्वयं स्वीकृतम् उभयत्रापि समानया युक्त्या द्रव्यविधायकत्वं वदति। तयोः वाक्ययोः कश्चन सम्बन्धः इति नास्ति। अग्निहोत्रं जुहोति इति एकम् उदाहरणम्, आघारम् आघारयति इति अपरम् उदाहरणं। यथा वा चित्रयायजेत इति एकम् उदाहरणं, बहिष्पवमान किम् पृष्ठैः स्तुवते आज्यैः स्तुवते इति अन्यद् उदाहरणम्। उभयत्रापि एकम् एकं पदम् आदाय चित्रयायजेत इत्यत्र यथा वा कर्मनामधेयत्वं तद्वदेव आज्यैः स्तुवते इत्यत्रापि आज्यशब्दस्य कर्मनामधेयत्वम् इति निरूपणं कृतं किल? तद्वदेव अत्रापि भिन्नं भिन्नं वाक्यम्। अग्निहोत्रं जुहोति इत्यत्र विद्यमान अग्निहोत्र शब्दः कर्मनामधेयं न भवति, किन्तु देवता विधायकं भवति इति पूर्वपक्षी कथयति। एवमेव आघारम् आघारयति इत्यत्र आघार शब्दः आघारम् इति द्वितीयान्तं यत् पदं वर्तते तत्र प्रातिपदिकमस्ति किल आघार शब्दः, सः शब्दः द्रव्यमेव बोधयति, न कर्मणः नामधेयं भवति इति पूर्वपक्षी कथयति। सम्यक् अधुना गृहीतं किल? अधुना सिद्धान्तः उच्यते। अस्माभिः सिद्धान्तः पूर्वमेव सम्यक् पठितः, न्यायप्रकाशे बहु विचारः कृतः अस्मिन् विषये। स एव विषयः संग्रहरूपेण अस्ति अत्र। अग्निर्ज्योतिर्ज्योतिरग्निस्वाहा इति सायं जुहोति, सूर्योज्योतिर्ज्योतिः सूर्यस्वाहा इति प्रातः इति विहितेन मन्त्रेण प्राप्तत्वात् देवता न विधेया। पूर्वपक्षी किम् अकथयत्? अग्निहोत्रमित्यत्र अग्निः देवता विधीयते गुणः इति अवदत्, परन्तु सा देवता गुणः अन्येन प्रकारेण प्राप्नोति। कथम् इत्युक्ते मन्त्रबलात् प्राप्नोति इति सिद्धान्तिना उच्यते। तदेव तत् प्रख्यापकं शास्त्रं, तत् प्रापकं शास्त्रं। तत् इत्युक्ते पूर्वपक्षिणा अग्निहोत्रमित्यत्र यः गुणः विधेयत्वेन अभिमतः सः गुणः प्रकारान्तरेण प्राप्नोति इत्यर्थः। प्रकारान्तरेण प्राप्नोति इत्यस्य अभिप्रायः कः? तादृश गुण प्रापकं शास्त्रान्तरं प्रमाणान्तरं वर्तते इत्यर्थः। तदेव तत् प्रख्यापकं प्रापकं शास्त्रम्। अत्र मन्त्रः तादृश देवता प्रापकः वर्तते। अयं विषयः गृहीतः किल? प्रथमपङ्क्त्या यः अर्थः उक्तः सः अर्थः गृहीतः वा? अतः अग्नि सूर्य देवताकस्य सायं प्रातः कालयोः नियमेन अनुष्ठेयस्य कर्मणः अग्निहोत्रम् इति यौगिकं नामधेयम्। ततः इत्युक्ते एवं रूपेण मन्त्रवर्णात् प्राप्तिः अस्ति इति कृत्वा अग्निसूर्यदेवताकस्य उभयदेवताकस्य सायं प्रातः कालयोः नियमेन अनुष्ठेयस्य कर्मणः इत्युक्ते कालद्वये क्रियते, परन्तु प्रयोगः कर्म एकं भवति, मिलित्वा एकं कर्म भवति। प्रातः काले क्रियमाणः अनुष्ठीयमानः एवं सायंकाले अनुष्ठीयमानः, उभाभ्यां मिलित्वा एकं कर्म सम्पद्यते। तस्य कर्मणः अग्निहोत्रम् इति नामधेयं भवति।
सायं प्रातः कालयोः नियमेन अनुष्ठेयस्य कर्मणः अग्निहोत्रम् इति यौगिकं नामधेयम्। योगश्च बहुव्रीहिना दर्शितः अग्नये होत्रम् अस्मिन् इति अग्निहोत्रं कर्म। एतावता अग्निहोत्र पदविषये विचारः कृतः। चतुर्गृहीतं वा एतदभूत् तस्य आघारम् आघार्य इत्यनेनैव आज्यद्रव्यस्य प्राप्ततया। आज्यम् अत्र आघार शब्देन उच्यते, तदेव अत्र विधीयते। आज्यं द्रव्यमेव विधीयते इति पूर्वपक्षिणा उक्तं। तथा नास्ति। आज्यद्रव्य प्रापकं शास्त्रम् अन्यदस्ति। किं तत्? चतुर्गृहीतं वा इति यद् शास्त्रमस्ति तदेव शास्त्रम् आज्य विधायकं वर्तते। चतुर्गृहीतम् आज्यं भवति इति अनेन वाक्येन ज्ञायते। तथा च द्रव्यस्य आज्यस्य प्राप्तिः प्रकारान्तरेण अस्ति इत्यर्थः। इत्यनेनैव आज्यद्रव्यस्य प्राप्ततया क्षरद्घृत संस्कारस्य अविधेयत्वात्। अत्र द्रव्यमपि न विधीयते, तस्य संस्कारः अपि न विधीयते। अविधेयत्वात् आघार शब्दः अपि यौगिकं कर्म नामधेयं भवति। तस्य विवरणं क्रियते। यस्मिन् कर्मणि नैऋतीं दिशम् आरभ्य ऐशानीं दिशम् अवधिं कृत्वा संतत्या इत्युक्ते मध्ये विच्छेदं विना इत्यर्थः घृतं क्षार्यते तस्य कर्मणः एतत् नाम भवति। आघार आघारः इति कर्मणः नाम भवति। अर्थः गृहीतः किल? गृहीतः। अस्माभिः स्मार्तेऽपि एतादृशं कर्म क्रियते, अतः क्लेशो न भवति अवगन्तुं। ननु नामधेयत्वे सति उद्भिदा यजेत, ज्योतिष्टोमेन यजेत इत्यादौ इव धात्वर्थेन करणेन सामानाधिकरण्याय अग्निहोत्रेण जुहोति आघारेण आघारयति इति तृतीयया भवितव्यम्। पूर्वपक्षी पृच्छति, यदि कर्मनामधेयं भवति अयं शब्दः आघार शब्दः वा अग्निहोत्र शब्दः वा, तर्हि तृतीयान्तत्वेन किल भाव्यम्? तदानीमेव सामानाधिकरण्यं सिद्ध्यति, समानार्थबोधकत्वम् इति सोदाहरणं पृच्छति। उदाहरणं किम्? उद्भिदा यजेत, ज्योतिष्टोमेन यजेत इति प्रश्नः अयम् उक्तः। तस्य उत्तरम् उच्यते न एषः दोषः। तृतीयान्तत्वं यद्यपि अस्य नास्ति शब्दस्य, अथापि कर्मनामधेयत्वं युज्यते एव। तृतीयान्तत्वं नास्ति इति न दोषः। कथम्? अनुष्ठानात् ऊर्ध्वं धात्वर्थस्य सिद्धत्व आकारेण करणत्वे अपि ततः पूर्वं साध्यत्व आकारं वक्तुम् अग्निहोत्रम् आघारम् इति द्वितीयायाः युक्तत्वात्। अयमपि विषयः अस्माभिः पूर्वं पठितः वर्तते। पश्यन्तु, अग्निहोत्र होमेण स्वर्गं भावयेत् इति अर्थः। एवं आघारेण दर्शपूर्णमास उपकारं भावयेत् इति अर्थः। वास्तविकतया अयमेव वाक्यस्य अर्थः। अत्र पश्यन्तु, अग्निहोत्रं जुहोति इत्यत्र किल अग्निहोत्रं जुहुयात् स्वर्गकामः इति वाक्यं स्वीकृत्य अधुना अस्माभिः अर्थः वर्णितः। किमिति? अग्निहोत्र होमेन स्वर्गं भावयेत् इति। तर्हि अग्निहोत्र होमः स्वर्गं प्रति साधनं भवति इति अवगम्यते। साधनं कदा भवति? यदा अनुष्ठितः भवति तदनन्तरं तत् साधनं भवति। अनुष्ठानात् प्राक् न साधनं भवति। अयं विषयः सम्यक् गृहीतः वा? पश्यन्तु, अत्रैव अहम् अन्यद् उदाहरणं वदामि। चरुणा यजेत इति अस्ति इति चिन्तयतु। चरुः द्रव्यं, चरुः अधुना साधनं।
एतावता चरोः पाकः न कृतः इति चरु न सम्पादितः तण्डुलावस्थायामेव अस्ति इति चिन्तयतु। तदानीं तस्य साधनत्वं भवति वा करणत्वं सिद्धं भवति वा? न भवति। न भवति। अतः अस्माभिः आदौ किं सम्पाद्यं वर्तते? साधनं सम्पादनीयं भवति। सम्यक्। अर्थात् आदौ चरुं भावयेत् इति एकं वाक्यं वक्तव्यं भवति। आदौ तदुक्त्वा वा अथवा एवं किम् अर्थं स्वीकृत्य वा कार्यं कर्तव्यं भवति। चरुं सम्पाद्य ततः सम्पादितेन सिद्धेन चरुणा कर्म कर्तव्यम् इति स्थितिः वर्तते। तद्वदेव अग्निहोत्रेण स्वर्गं भावयेत् इत्युक्ते आदौ अग्निहोत्रं भावयेत् कुर्यात्। तर्हि साधनापेक्षया आदौ साध्यत्वं तस्य कर्मणः अपेक्षितमस्ति किल? अर्थः गृह्यते वा? गृह्यते। तर्हि अग्निहोत्रस्य साधनत्वसिद्धेः प्राक् का अवस्था वर्तते? साध्यावस्था वर्तते। इदं तु सर्वैः अङ्गीकर्तव्यमेव, पूर्वपक्षिणा वा सिद्धान्तिना वा। तर्हि अग्निहोत्रं यावत् साधनत्वम् आप्नोति ततः प्रागेव साध्यत्वम् आप्नोति। तादृश साध्यत्व अवस्थायां द्वितीया विभक्तिः तत्र योजयितुं शक्यते न वा? अग्निहोत्रं भावयेत् इति साध्यत्वं बोधयितुं द्वितीया विभक्तेः योजनं कर्तुं शक्यते। अभिप्रायः गृहीतः वा? गृहीतः। तर्हि तस्याम् अवस्थायां यद् द्वितीया विभक्तित्वं तस्य युज्यते तदेव अत्र निरूप्यते। अग्निहोत्रम् आघारम् इति प्रयोगः क्रियते इति कथयति। न एषः दोषः अनुष्ठानात् ऊर्ध्वम् अनुष्ठानस्य अनन्तरं धात्वर्थस्य अग्निहोत्रस्य कर्मणः सिद्धत्वाकारेण करणत्वे अपि ततः पूर्वम् अनुष्ठानात् प्राक् साध्यत्व आकारं वक्तुम् अग्निहोत्रम् आघारम् इति द्वितीयायाः युक्तत्वात्। अभिप्रायः गृहीतः किल? गृहीतः। न च अत्र द्वितीयानुसारेण, तर्हि अत्र द्वितीया अस्ति इति कृत्वा अग्निहोत्रकर्मणः उद्देश्यत्वम् एवम् आघारम् इत्यत्र द्वितीया विभक्तिः अस्ति इति कृत्वा आज्यस्य संस्कारः किम् उद्देश्यत्वम् इति न वक्तव्यम्। अन्यत्र वक्तुं शक्यते व्रीहिं प्रोक्षति इत्यादिषु। कुतः? व्रीहयः सिद्धाः एव गृह्यन्ते तत्र। यागे सिद्धव्रीहीणामेव ग्रहणम्। अतः तेषां व्रीहीणाम् उद्देश्यत्वं द्वितीयया बोधयितुं शक्यते। अतः तत्र उद्देश्यत्वं सम्यक् भवति। पश्यन्तु, तदेव वदति व्रीहीन् प्रोक्षति इत्यादौ इव संस्कारः न शङ्कनीयः। न च अत्र इति वर्तते किल? न च अत्र शङ्कनीयः। व्रीहीन् प्रोक्षति इत्यत्र संस्कारः भवति। प्रोक्षणं संस्कारः, प्रोक्षणेन संस्कार्यः भवति व्रीहिः, तत्र सम्यक् भवति। अत्र तद्वत् न भवति। व्रीहि शब्दवत् अग्निहोत्र आघार शब्दयोः प्रसिद्ध द्रव्यवाचकत्वा भावेन क्रियावाचित्व अभ्युपगमात्। किंच व्रीह्यादि शब्दाः द्रव्ये रूढाः, तेषाम् अर्थः प्रसिद्धः लोके। अग्निहोत्रादि शब्दार्थस्तु न प्रसिद्धः। अतः द्रव्यवाचकत्वम् अवश्यं वक्तव्यम् इति नियमो नास्ति। तदेव वदति व्रीहि शब्दवत् अग्निहोत्र आघार शब्दयोः प्रसिद्ध द्रव्यवाचकत्व अभावेन क्रियावाचित्व अभ्युपगमात् क्रियावाचित्व अंगीकारात् इत्यर्थः। तस्मात् अग्निहोत्र आघार शब्दौ दर्वी होम उपांशु याजयोः गुण संस्कार विधायिनौ न भवतः।
अर्थात अग्निहोत्र शब्देन दर्वीहोमे देवता विधीयते इति यदुक्तं तद् नास्ति। एवं उपांशु यागे आज्य विधानं क्रियते आघार शब्देन इति यदुक्तं तदपि नास्ति। किन्तु कर्मान्तरयोः नामनी मिलित्वा उच्यते। उभयोः मिलित्वा निर्देशः आघारस्य अग्निहोत्रस्य च, अतएव नामनी इति वर्तते द्विवचनान्तं पदम्। तस्मात् अग्निहोत्र आघार शब्दौ दर्वीहोम उपांशु याजयोः गुण संस्कार विधायिनौ न भवतः, किन्तु कर्मान्तरयोः नामनी। अधुना श्लोकाः पठ्यन्ते। अग्निहोत्रं जुहोति आघारम् आघारयति इत्यमु। असौ अमु अमी इति वर्तते किल, तत्र अमु इति द्विवचनान्तं पदं तदेव अत्र गृहीतम्। अग्निहोत्रम् इति एकं वाक्यं, जुहोति इति आघारम् आघारयति इति एकं वाक्यम्, अमु इदं द्वयं विधेयौ गुणसंस्कारौ आहोस्वित् कर्म नामनि। विधेयौ विधायकौ वा गुणसंस्कारो वा इत्युक्ते आज्यसंस्कारः वा। गुणसंस्कारौ आहोस्वित् कर्म नामनि। अनन्तरम् अग्नये होत्रम् अत्र इति बहुव्रीहि गतः अनलः गुणः विधेयः। अर्थात् अग्नये होत्रम् इति बहुव्रीहिः अत्र स्वीक्रियते। तत्र अग्नये इति चतुर्थ्यन्तपदेन देवता उच्यते किल, सा एव देवता अनेन शब्देन विधीयते इति पूर्वपक्षी कथयति। अग्नये होत्रम् इति बहुव्रीहि गतः अनलः अग्निः गुणः विधेयः। अग्निहोत्रं जुहोति इत्यत्र अग्निहोत्र शब्देन अनलः अग्निः विधेयः भवति इति पूर्वपक्षिणा उच्यते। एवम् अग्रे आघारमाघारयति इत्यत्र नामत्वे रूपं न स्यात्। अत्रैव पश्यन्तु, अग्निहोत्रं जुहोति इत्यत्र यदि अग्निदेवता न विधीयते तर्हि तस्मिन् कर्मणि देवतायाः यागस्वरूपस्य प्राप्तिः न स्यात् इति युक्तिं वदति। नामत्वे रूपं न स्यात्। एतावत्पर्यन्तम् अग्निहोत्रशब्दविषये कृतः विचारः श्लोके संगृहीतः। अनन्तरम् आघारशब्दे उच्यते क्षरद्घृते संस्क्रिया आघारमाघारयति इत्युक्ता द्वितीयया। क्षरद्घृते संस्क्रिया संस्कारः विधीयते, आघारयति इति संस्कारः विधीयते। कथम् इदं ज्ञायते? द्वितीयया, द्वितीया भक्तिः अस्ति किल, तया इदम् अवगम्यते। आघारेण आघारं संस्कुर्यात्, अर्थात् आघरणेन क्षारणेन आघारं द्रव्यम् आज्यं संस्कुर्यात् इत्यर्थः पूर्वपक्षे। आघारेत्यग्निहोत्रेति यौगिके कर्म नामनि। अत्र सिद्धान्तः आरभ्यते। पश्यन्तु, श्लोकद्वयम् अनन्तरं तृतीये श्लोके प्रथम द्वितीय पादौ एतावत्पर्यन्तं पूर्वपक्षः। तृतीयपादादारभ्य अग्रे सार्ध श्लोकद्वयं सिद्धान्तः श्लोकद्वयेन सिद्धान्तः उक्तः। तत्र एवम् आरभ्यते अग्नि आघारेत्यग्निहोत्रेति यौगिके कर्म नामनि। इत्युक्ते इदं शब्दद्वयमपि यौगिकवृत्त्या कर्म नामधेयं भवति। कथं देवता प्राप्तिः कथम् इति चेत् अग्निर्ज्योतिरिति प्रोक्तः मन्त्रात् देवः, देवः अग्निर्ज्योतिरिति मन्त्रेण प्रोक्तः, तर्हि मन्त्रेण देवता प्राप्तिः अस्ति। तथा घृतमपि प्राप्तं केन वाक्येन? चतुर्गृहीतवाक्योक्तम्। अत्रैव वाक्यं चतुर्गृहीतं वा एतदभूत् इति वाक्यं प्रदर्शितं किल, तेन वाक्येन अत्र चतुर्गृहीतम् आज्यं प्राप्तं। तर्हि श्रूयमान द्वितीयायाः का गतिः इति चेत् द्वितीयायास्त्वियं गतिः, तस्य एषा गतिः वर्तते। तस्याः द्वितीयायाः एषा गतिः। का गतिः? न असाधिते हि धात्वर्थे करणत्वम्,
अतः अस्य सा असाधिते पदार्थे करणत्वं न युज्यते। अतः पूर्वं तत् साध्यं भवेत्, तदनन्तरम् अर्थात् सिद्ध्यनन्तरमेव तत् साधनं भवितुमर्हति। तर्हि साध्यावस्थायां या द्वितीया योजयितुं शक्या सा एव अत्र अस्ति। न असाधिते हि धात्वर्थे करणत्वं, ततः अस्य सा द्वितीया भवति। सा द्वितीया किं बोधयति? साध्यतां वक्ति। संस्कार साध्यतां वक्ति इति एतावत्पर्यन्तम् एकः विषयः। अतः संस्कारो नैव आशङ्क्यः क्रियात्वतः। अत्र व्रीहिन् प्रोक्षति इतिवत् संस्कारः नैव आशङ्क्यः क्रियात्वतः नैव संस्कारः आशङ्क्यः इति एतावता अधिकरणे विद्यमानाः सर्वे विषयाः संगृहीताः पञ्चसु श्लोकेषु। श्लोकार्थः सम्यक् गृहीतः किल? कोऽपि संशयः वर्तते वा? नास्ति। अग्रिमम् अधिकरणमपि पठामः। कोऽपि संशयः अस्ति वा? नास्ति। ஆனா இப்போ அந்த நியாயப்பிரகாசத்தை சொன்ன மாதிரி அக்னயே ஹோமஹா அக்னவ சப்தமி சொன்னோம் இல்லையா, அக்னவ் ஹோமஹான்ற ஒரு பிரக்ஷம் கூட அந்த சொன்னா இல்லையா அதிகரணம் கூட? तथा वक्तुं न शक्यते। कुतः? मंत्रवर्णात् देवता प्राप्तिर्भवति, परन्तु आधाररूपे आधारत्वेन अग्नेः प्राप्तिर् न भवति। यदि मंत्रवर्णात् अग्निः आधारः इति लभ्यते तर्हि अस्माभिः तथा वक्तुं शक्यते अग्नौ होमः इति। परन्तु मंत्रवर्णात् देवतायाः किल प्राप्तिः भवति। भेदः विहितः वा? अत एव अग्नये होत्रम् इत्येव बहुव्रीहिः उच्यते, न तु अग्नौ इति। किञ्च यदाहवनीये जुहोति इति वाक्येन अग्निः आधारः इति प्राप्नोति, न तु अनेन मन्त्रेण। अग्रिमम् अधिकरणम्। अत्रापि प्रत्युदाहरणसङ्गतिः एव। कुतः? वाक्यभेदोऽपि नास्ति दोषः, मत्वर्थलक्षणापि नास्ति। पूर्ववत् अत्र तत् प्रख्यापकं प्रापकं शास्त्रमपि नास्ति। अतः अस्मिन् अधिकरणे पञ्चमे अधिकरणे यद् वाक्यं गृह्यते श्येनेन अभिचरण यजेत इति, तत्र विद्यमान श्येन शब्दस्य कर्मनामधेयत्वं न युज्यते, किन्तु गुणविधायकत्वमेव। कुतः? पूर्वोक्त दोषाः त्रयः अपि न भवन्ति, वाक्यभेदोऽपि नास्ति, एवं मत्वर्थलक्षणापि नास्ति, एवमेव तत्प्रख्यापकं शास्त्रमपि नास्ति इति पूर्वपक्षी कथयति इति कृत्वा पूर्वाधिकरणेन अस्य अधिकरणस्य प्रत्युदाहरणसङ्गतिः। पञ्चमाधिकरणम् आरचयति। श्येनेन अभिचरन् मर्त्यो यजेतेति श्रुतो गुणः, विधीयते पक्षिरूपो नाम वा तस्य कर्मणः। श्येनेनेति गुणः काम्यः सौमिकः सोमबाधय, न चित्रावद्वाक्यभेदो रूढेश्चैव मनुग्रहः। यथा वै श्येन इत्युक्ता ह्युपमानोपमेयता, नैकस्मिंस्तेन गौण्यास्य वृत्त्या स्यात् कर्म नामता इति त्रयः श्लोकाः वर्तन्ते। श्येनेन अभिचरन् यजेत इत्यत्र कर्मनामत्वे, श्येन शब्दस्य कर्मनामत्वे द्रव्यदेवतयोः अभावात् यागस्वरूपमपि न सिद्ध्येत्। पश्यन्तु, श्येनेन अभिचरन् यजेत इत्यत्र पूर्वपक्षिणा कीदृशः अर्थः उच्यते इत्युक्ते श्येन पक्षी द्रव्यत्वेन विधीयते, दध्ना जुहोति इतिवत् तृतीयान्तं पदमस्ति। अतः यथा अग्निहोत्रहोमोद्देशेन दधि विधीयते द्रव्यत्वेन, तद्वत् अत्रापि श्येन शब्द वाच्यः यः पक्षी सः द्रव्यत्वेन विधीयते इति कथयति। यदि अत्र श्येन शब्दः कर्मनामधेयं सिद्धान्तानुसारेण, तर्हि तस्मिन् कर्मणि द्रव्यलाभो न स्यात्।
तदेव वदति कर्मणामत्वे द्रव्यदेवतयोः अभावात् यागस्वरूपमपि न सिद्ध्येत् ततः सोमयागे नित्यं सोमद्रव्यं बाधित्वा सोमस्य स्थाने पक्षिद्रव्यरूपगुणः काम्यः विधीयते। पश्यन्तु, अनेन वाक्येन श्येनेन आभिचरन् यजेत इत्यत्र गुणः विधीयते इत्युक्ते किम् उद्देशेन विधीयते इति प्रश्नः भवति। यथा दध्ना जुहोति इत्यत्र दधि विधीयते इत्युक्ते किम् उद्देशेन इति अवश्यं पृच्छते। अनन्तरम् अग्निहोत्र होमेन होमोद्देशेन इति प्रकरणात् अवगम्यते। तद्वत् अत्रापि सोमयागोद्देशेन शेनरूपद्रव्यं विधीयते इति पूर्वपक्षी वदति। तदानीम् अस्माकं प्रश्नः भवति, सोमयागे उत्पन्नशिष्टं द्रव्यं सोमः अस्ति किल, तर्हि इदं द्रव्यं कथं तत्र अन्वयति? इदं तु द्रव्यम् उत्पन्नशिष्टम्, उत्पत्तिशिष्टं न। सोमस्तु उत्पत्तिशिष्टं प्रबलम्, अतः तेनैव आकाङ्क्षायाः शान्तत्वात् पुनः द्रव्यापेक्षा न भवति इति चेत् तदानीं वदति अत्र फलाय गुणः विधीयते। यथा दध्ना इन्द्रियकामस्य जुहुयात् इत्यत्र दधि फलोद्देशेन विधीयते, तत्र अग्निहोत्रं कर्म आश्रयः भवति इति उक्तं। तद्वत् अत्रापि नित्यद्रव्यं यदस्ति सोमः तद् बाधित्वा इदं द्रव्यं विधीयते। किमुद्देशेन? शत्रुहिंसाम् उद्दिश्य। तस्य किञ्चित् अनिष्टं भवतु इति किल इच्छया क्रियते, अतः तदेव फलमत्र तदुद्देशेन विधीयते इति। पश्यन्तु, ततः सोमयागे नित्यम् उत्पत्तिशिष्टं नित्यं यद्द्रव्यं सोमद्रव्यं तद् बाधित्वा सोमस्य स्थाने पक्षिद्रव्यरूपगुणः काम्यः गुणः विधीयते। तथा सति शेनशब्दस्य पक्षिणि लोके सिद्धा रूढिः अनुगृह्यते। तेन को लाभः इत्युक्ते, यदि शेनशब्दः कर्मनामधेयं तर्हि कथं प्रसिद्धः लोके कश्चन अर्थः वर्तते शेनशब्दस्य पक्षी इति, सः त्यक्तः स्यात्। यदि शेनशब्देन द्रव्यं विधीयते इति उच्यते तर्हि प्रसिद्धार्थग्रहणं सिद्ध्यति इति लाभः वर्तते पूर्वपक्षे। तथा सति शेनशब्दस्य पक्षिणी लोकसिद्धा रूढिः अनुगृह्यते। न च गुणविधित्वे चित्रायामिव वाक्यभेदः आपादयितुं शक्यः। पश्यन्तु, अत्र गुणः विधीयते चेत् वाक्यभेदापत्तिः अस्ति इति वक्तुं शक्यते वा इति चेत् न शक्यते। कुतः एकः एव गुणः विधीयते। चित्रयाजेत पशुकामः इत्यत्र तु चित्रत्वं स्त्रीत्वम् इति गुणद्वयं तत्र विधातव्यम् आसीत्। अत्र तु तथा नास्ति, एकः एव गुणः शेन पक्षी इति। अतः अनेकविधान प्रयुक्तवाक्यभेदः नास्ति, अर्थः गृह्यते किल? न गृह्यते। न च गुणविधित्वे चित्रायामिव वाक्यभेदः आपादयितुं शक्यः, न च शक्यः आपादयितुम्, अर्थात् दोषो नास्ति। चित्रत्व स्त्रीत्ववत् अत्र गुणद्वय अभावात् इति पूर्वपक्षे प्राप्ते सिद्धान्तः उच्यते। यथा वै शेनः निपत्य आदत्ते एवमयं द्विषन्तं भ्रातृव्यं निपत्य आदत्ते यम् अभिचरति शेनेन इति वाक्येन उक्तः उपमान उपमेय भावः। यथा वै इत्यत्र यथा इत्यारभ्य तथा इति अस्ति किल, तेन अवगम्यते। यथा वै तत्र वाक्येनोक्त उपमान उपमेय भावः पक्षिणि एकस्मिन् न युज्यते। उपमान उपमेय भावः यत्र उच्यते तत्र पदार्थद्वयम् अपेक्षितम्। चंद्र इव मुखम् इति वक्तव्यं, चंद्र इव चंद्रः इति वक्तुं न शक्यते। उपमानम् अन्यद् भवति, उपमेयः अन्यः भवति पदार्थः। अतः एकस्मिन् पक्षिणि वक्तुं न शक्यते। तस्मात् पक्षिणः उपमानस्य गुणः यः गुणः वर्तते, कः गुणः?
शेनपक्षी स्व आहार विषये मूषकः वा कोऽपि सर्पः वा तस्य आहारः भवति तदुपरि पतन् तं हन्ति इति कश्चन गुणः वर्तते हिंसां जनयति इत्यत्र तात्पर्यम् तर्हि शेनपक्षिणः यः स्वभावः स्वशत्रोः हिंसनमिति स एव गुणः अन्यत्र प्रदर्शनीयः न तु शेने एव पुनः प्रदर्शनीयः तदेव वदति तस्मात् पक्षिणः उपमानस्य गुणः तस्मिन् पक्षिणि विद्यमाने गुणः इत्युक्ते हिंसनं शत्रोः हिंसनं तादृशगुणः उपमेये कर्मणि अस्ति इति शेनशब्दस्य अभिचारकर्मनामत्वम् अभिचारात्मकं यत् कर्म तस्य नामत्वं भवति अभिचारकर्मनामत्वम् अधुना शेनेन यजेत इति वाक्यं स्वीकृत्य तत्र विद्यमान शेनशब्दस्य कर्मनामधेयत्वं कथमिति निरूपितम् अनेनैव प्रकारेण अन्यत्रापि शब्देषु कर्मनामधेयत्वं निर्णीयते कुत्र इत्युक्ते संदंशेन अभिचरन् यजेत इति एकं वाक्यं यथा शेनेन अभिचरन् यजेत इति वर्तते वाक्यं तद्वदेव संदंशेन अभिचरन् यजेत इति एकं वाक्यं तस्मिन् वाक्ये संदंशः इति शब्दः वर्तते तस्य शब्दस्य गुणसमर्पकत्वं वा कर्मनामधेयत्वं वा इति विचारः गुणः इत्युक्ते संदंशो नाम किडिकी इत्युच्यते किल तमिळ् भाषायां स एव तादृशद्रव्यं विधीयते वा एवं किञ्चित् अस्माभिः गृह्यते एवं भवति मध्ये पदार्थस्य ग्रहणम् एवं क्रियते किडिकी इत्युच्यते तमिळ् भाषायां तादृशद्रव्यस्य विधानं क्रियते वा संदंशशब्देन अथवा कर्मनामधेयं वा इति कर्मनामधेयमिति सिद्धान्तः तस्य कारणं किम् इति तु वाक्यं वर्तते किं वाक्यं पश्यन्तु संदंश शब्दश्च संदश्यते पार्श्वद्वये इति कोणद्वये एवं संदश्यते एवं सम्यक् गृह्यते इत्यर्थः पार्श्वद्वये निपीड्य दुरादेयं तेन किं भवति इत्युक्ते एवं सम्यक् संगृह्य किं करोति इत्युक्ते दुरादेयम् इत्युक्ते आदातुं क्लिष्टं पदार्थं गृह्णाति इत्युक्ते पश्यन्तु लोहकारः भवति किल लोहकारः ज्ञायते किल पट्टरे इरुम्बुकार सः किं करोति सम्यक् तप्त अयः पदार्थं गृह्णाति संदंशेन सम्यक् गृह्णाति तेन किं भवति पश्यतु संदंशेन ग्रहीतुं क्लिष्टः यः पदार्थः सोपि गृह्यते संदंशेन गृह्यते एवं गृहे अपि तथैव अस्माभिः एवं सम्यक् गृहे अपि तथैव क्रियते तर्हि संदंशः अत्र उपमानं भवति उपमेयस्तु संदंशाख्यं कर्म तत् कर्म किं करोति यः शत्रुः अस्माभिः जेतुमपि न शक्यः क्लिष्टः तमपि गृह्णाति तमपि सम्यक् पीडयति इत्यर्थः तर्हि संदंशः इति कर्मनामधेयं भवति इति उच्यते तस्य विवरणं क्रियते संदंश शब्दश्च संदश्यते पार्श्वद्वये निपीड्य दुरादेयम् आदातुम् अयोग्यमपि पदार्थं तप्त अयोगोलकादिकं परिगृह्यते अनेन इति व्युत्पत्त्या दुरादेय आदान साधन विशेषे साधन विशेषो नाम आदातुं यद् उपयुज्यते तत् इत्यर्थः अयमर्थः लोके प्रसिद्धः यथा च एतादृश साधन विशेषेण संदंशेन लोके दुरादेयं वस्तु गृह्णाति तद्वत् अनेन संदंशाख्येन कर्मणा क्रतुना दुरादेयं शत्रुम् आदत्ते स्ववशम् आदत्ते इत्यर्थः तर्हि संदंश शब्दः अपि अत्र शेन शब्दवत् कर्मनामधेयं भवति कुतः उपमान उपमेय भावस्य भिन्नवृत्तित्वात् एवमेव अन्यदपि उदाहरणं गवा अभिचर्यमानः यजेत इति वाक्यं
अत्र गोशब्दः वर्तते गवा इति तृतीयान्तं पदं तत्र गोशब्दस्य द्रव्यमर्थः वा कर्मनामधेयं वा कर्मणः नाम वा इदम् इति विचारः पूर्वोदेव अत्रापि एकं वाक्यं वर्तते यथा गावः गोपायन्ति इति तस्य अर्थः उच्यते यथा वा गावः परकृत अभिघातात् स्ववत्सान् पालयन्ति अन्यः कश्चन पशोः शाबकः यः भवति वत्सः तं ताडयितुम् आगतः चेत् सा गौः किं करोति माता ताडयितारं वारयति वारयित्वा स्वपुत्रं रक्षति पालयति तद्वदेव इदं कर्म इति तत्र उच्यते पश्यन्तु यथा वा गावः परकृत अभिघातात् स्ववत्सान् पालयन्ति एवम् अयमपि गोसंज्ञकः क्रतुः परकृतात् अभिचारात् यजमानं पालयति इत्यर्थः तर्हि अत्रापि गौः उपमानं भवति उपमेयः गोनामकः यागः यथा शेनपक्षी उपमानं शेनसंज्ञकयागः उपमेयः यथा वा संदंशः उपमानं तत्संज्ञकः संदंशसंज्ञकः क्रतुः उपमेयः तद्वत् गौः अत्र उपमानं गोसंज्ञकः यागस्तु उपमेयः तथैव तदेव उच्यते पश्यन्तु यथा संदंशेन दुरादानम् आदत्ते यथा गावः गोपायन्ति इति वाक्यशेषः एतत् सर्वं कथम् अवगम्यते वाक्यशेषात् इत्युक्ते अर्थवादवाक्ये एवं रूपेण निरूपणं कृतं तद्वशात् अवगम्यते इति वाक्यविशेषाभ्याम् उपमान उपमेय भावाभिधानात् अवगम्यते इत्यर्थः शेनेन अभिचरन् मर्त्यः यजेत इति वाक्यम् उदाहृतम् इति श्रुतौ अस्मिन् श्रुतिवाक्ये गुणः विधीयते कः गुणः पक्षिरूपः गुणः विधीयते अथवा नाम वा तस्य कर्मणः इदं नामधेयं वा इति विचारः तर्हि प्रथमेन श्लोकेन विषयवाक्यं प्रदर्शितं तत्र कः संशयः इति उक्तम् अनन्तरं शेनेनेति गुणः काम्यः सौमिकः सोमबाधया नित्यस्य सोमद्रव्यस्य बाधं कृत्वा शेन गुणः पक्षी काम्यतया विधीयते इति पूर्वपक्षः न इति सिद्धान्तः चित्रावत् न इति न सिद्धान्तो नास्ति इतोपि पूर्वपक्षः अनुवर्तते पूर्वपक्षी एव कथयति चित्रावत् वाक्यभेदो नास्ति यदि वाक्यभेदः स्यात् अत्र अर्थात् अत्र शेन गुणः पक्षी विधीयते अन्यः अपि कश्चन गुणः विधीयते चेत् तदानीं चित्रयायजेत इत्यत्र अनेकविधानप्रयुक्त वाक्यभेदः यथा उक्तं तथा अत्र स्यात् परन्तु तथा नास्ति तदर्थं न इति उपयुज्यते एतावता पूर्वपक्षः न समापितः शेनेनेति गुणः काम्यः सौमिकः सोमबाधया अत्र न चित्रावद्वाक्यभेदः इति पूर्वं वा कर्मनामधेयत्वे या युक्तिः उक्ता सा अत्र नास्ति इति निरूपितं भवतु अत्र गुणः विधीयते चेत् को लाभः इति चेत् रूढेश्चैव मनुग्रहः रूढ्यर्थः अनुगृहीतः भवति इति एतावत्पर्यन्तं पूर्वपक्षः सम्पूर्णः श्लोकः गृहीतः पूर्वपक्षनिरूपणार्थम् इतः परं सिद्धान्तः यथा वै शेन इत्युक्ता ह्युपमानोपमेयता अर्थवादवाक्ये उपमान उपमेय भावः यस्मात् निरूपितः तस्मात् न एकस्मिन् तेन गौण्या अस्य वृत्त्या स्यात् कर्मनामता न एकस्मिन् उपमान उपमेयता स्यात् उपमान उपमेय भावः एकस्मिन्नेव पदार्थे न भवति तदर्थं द्वौ पदार्थौ अपेक्षितौ तथा च उपमानं भवति शेनपक्षी उपमेयः भवति यागः तेन तस्मात् गौण्या
वृत्त्या गौण्या इत्युक्ते यौगिकवृत्त्या स्यात् कर्म नामतः गौण्या इत्युक्ते यौगिकवृत्त्या इत्यपि नास्ति गौणी वृत्तिः इति अग्रे निरूप्यते अस्मिन्नेव पादे अन्ते एकम् अधिकरणं वर्तते तत्र गौणी वृत्तिः इति निरूप्यते तद्गत सजातीय गुणवत्वं स्वशक्य गुण सजातीय गुणवत्वम् इति निरूप्यते अग्रे तत्रैव वयं पठितुं शक्नुमः अत्र केवलं नाम ज्ञातव्यं वर्तते गौण्या वृत्त्या स्यात् कर्म नामता इति सिद्धान्तः एतावता इदम् अधिकरणम् अत्र समाप्यते वागीशाद्या सुमनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्या स्युः तं नमामि गजाननं गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः।